हरि बोला हरि बोला हरि बोला। पश्यन्तात्मानवस्थितं चक्रो प्राप्तात्मानो न पश्यन्ति चेतसः तदादित्वं गतं तेजो जगदभासयतेऽखिलं यच्छन्द्रामसि यच्चाग्नो तत्तेजो विद्धि मामगो कामाविस्मजभूतानि धारयामहमोजसा कृष्णामि चौषधिः सर्वा सोममुत्मारसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानः समायुक्त्वा अजमन्यं चतुर्विधं सर्वश्च।